जनमङ्गलस्तोत्रम्। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्यैर्विविधैरुपहारकैः सम्पूजिताय भक्तौघशिताम्बरधराय च नाम्नामष्टोत्तरशतम् चतुर्वर्गमभीप्सताम् सद्यः फलप्रदम् नॄणाम् तस्य वक्ष्यामि सत्पते। अस्य श्रीजनमङ्गलाख्यस्य श्रीहरयष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य शतानन्दऋषिः अनुष्टुपछन्दः धर्मनन्दन श्रीहरिर्देवता धार्मिकैति बीजम् बृहद्व्रतधरैति शक्तिः भक्तिनन्दनैति कीलकम् चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वर्णिवेशरमणीयदर्शनम् मन्दहासरुचिराननाम्बुजम् पूजितम् सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। श्रीकृष्ण श्रीवासुदेवो नरनारायण प्रभुः भक्तिधर्मात्मजो जन्म कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्रतधरः शुद्धो राधा कृष्णेष्टदैवतः मरुत्सुतप्रियः काली भैरवाद्यति भीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्यास्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यर्थिकार्चितः क्षमानिधिस्तदोन्निद्रो ध्याननिष्ठस्तपप्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपातरस्थितिः प्रशान्तमूर्तिर्निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधुविप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायणः स्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिरुद ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्त सत्कीर्तिश्रुतसंश्रुतिमोचनः उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडुर्मिविजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामः सत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूपनानागुणविचेष्टितः इत्येतत् परमं स्तोत्रम् जनमङ्गलसंज्ञितम्। यः पठेत्तेन पठितम् भवेद्वै सर्वमङ्गलम्। यः पठेत् शृणुयाद्भक्त्या त्रिकालम् श्रावयच्च वा। एतत्तस्य तु पापानि नश्येयुः किल सर्वशः। एतत् संसेवमानानाम् पुरुषार्थचतुष्टये दुर्लभम् नास्ति किमपि हरिकृष्णप्रसादतः। भूतप्रेतपिशाचानाम् डाकिनि ब्रह्मरक्षसाम् योगिनीनाम् तथा बालग्रहादीनामुपद्रवः अभिचारो रिपुक्रूतो रोगश्चान्योऽप्युपद्रवः अयुतावर्तनादस्य नश्यत्येव न संशयः। दशावृत्त्या प्रतिदिनमस्याभीष्टम् सुखम् भवेत्। गृहिभिस्त्यागिभिश्चापि पठनीयमिदम् ततः। इति श्रीशतानन्दमुनिविरचितम् श्रीजनमङ्गलाख्यम्। सौख्यम्। श्रीहरयश्चोत्तरशतनामस्तोत्रम् सम्पूर्णम्।